श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीपरमगुरुभ्यो नमः। हरिः ओम्। श्रीमदानन्दतीर्थ भगवत्पादाचार्येभ्यो नमः। हरिः ओम्। अथ श्रीराघवेन्द्रतन्त्रं चतुर्थपटलः। श्रीराघवेन्द्रपूजाविधानम्। अथ पूजाविधिं वक्ष्ये। राघवेन्द्रार्य सद्गुरोः यतस्तुष्टेन गुरुणा हरौरुष्टोऽपि रक्ष्यते। घृतनित्याह्निकः शुद्धः स्वस्थश्चित्तः सुखासनः। आदौ पूजाङ्गभूतं च जपं कुर्यात् गुरोन्मनोः। प्राणानायम्यमन्त्रेण संस्मरेन्मूर्ध्नितं गुरुं। ऋषिच्छन्दो देवबीज शक्तिकीलान्यथोच्चरेत्। न्यासं ध्यानं जपं कृत्वा गुरुपादे समर्पयेत्। राघवेन्द्रगुरुं ध्यायेत् काषायाम्बरधारिणं। नीलाम्बुदसमाभासं भव्याङ्गं दीर्घबाहुकं। रक्तराजीवपत्राक्षम् ऊर्ध्वद्वादशपुण्ड्रकं। बद्धपद्मासनं देव स्वभावं दण्डधारिणम्। आनाभिलम्बितस्वच्छ तुलसीदलमालिकं। ज्ञानमुद्राभयकरं रणतेष्टसुरद्रुमम्। ध्यायामि गुरुमज्जाक्षं महासाम्राज्यशोभिनं। प्रसन्नमप्पण्णाचार्य योगीन्द्राद्यैः परिवृतम्। आवाहयामि त्वामत्र सर्वदेवैरधिष्ठितं। शिष्यसङ्घैः परिवृतम् इष्टदानोद्यतं प्रभुं। गुरुराजमहाराज द्विजराजादिसेवितः। स्वर्णपीठासनं तुभ्यं ददामि स्वीकुरु प्रभो। आगच्छ श्रीमहाराज सार्वभौमगुरुत्तम। यावत् पूजां करोम्यत्र तावत् सन्निहितो भव। श्रीगुरो राघवेन्द्रार्य भक्तवत्सलभूसुर। त्वदीयैः सकलैः साकम् अत्रस्थः सुस्थिरो भव। जय श्री गुरुराजेन्द्र राघवेन्द्र यतीश्वर। पूजां गृहीतुं भक्तस्य त्वं ममाभिमुखो भव। स्मृतिमात्रेण सन्तुष्ट प्रसिद्धकरुणानिधे। प्रसन्नो भवते पूजां यथाशक्ति करोम्यहम्। अभिव्यक्तस्वस्वरूप ज्ञानानन्दगुरुत्तम। मया दत्तं गृहाणार्घ्यं नमः सात्विक। भूलोकपावनार्थाय कृतावतरणप्रभो। पाद्यं गृहाणराजर्षे पवित्रं कुरु मां प्रभो। सदा साक्षात्कृतश्रीश केशवादिकरूपिणे। नमस्तुभ्यं मया दत्तं गृहाणाचमनं गुरो। प्रह्लादस्यावताराय कल्याणान्मुखरूपिणे। मधुपर्कं गृहाणेदं राजराजाय ते नमः। गुरुराजमहोदार स्नाने पाने च सर्वदा। क्षीरप्रियस्य ते गव्य पयसा स्नापयाम्यहम्। गुरुराघवराजेन्द्र त्वां दद्धा स्नापयाम्यहम्। सदा मे त्वत्प्रसादेन शान्तास्युर्दुरुपद्रवाः। महाबलिमहाप्राज्ञ गुरुराजघृतप्रिय। घृतेन स्नापयामि त्वां पुष्टिर्मे वर्धतां बलम्। मधुरं मधुरावारं मधुवाचं मधुव्रतं। मधुना स्नापयामि त्वं लोके मां मधुरं कुरु। सर्वरीशमनोहारिन् विषदोषनिवारण। शर्कराभस्नापये त्वां
शक्तराभं कुरुष्व मां बदरीकदलीच्यूतफलैस्त्वां स्नापयाम्यहं सफलं कुरु मे सर्वं तारकस्त्वं गुरुः प्रभो शुद्धैः शुद्धिप्रदैः शान्तशीतलैः सुखदर्शन शुद्धस्नानं कारयिष्ये शुद्धं मां कुरुते गुरो विधिबद्धसुतैलेन चम्पकाद्यैः सुगन्धिना कारये मङ्गलं स्नानं कुरु त्वं मम मङ्गलं भूलोकमध्यसंस्थित तीर्थपावनरूपिणं स्नापयामि सुतीर्थोक्तैः जलैर्मां पावय प्रभो स्वर्णप्रख्यं शशिप्रख्यं रविप्रख्यं सदम्बरं कौपीनं यतिराजेन्द्र सव्यानं च गृहाण भोः ऊर्मिकामौक्तिकादिस्रक् कुण्डलादिसुभूषणं गृहाण गुरुराजेन्द्र गुरु मां लोकभूषणं द्वादशाप्यूर्ध्वपुण्ड्राणि गोपीचन्दनगन्धतः विष्णुपादोदकं दास्ये साकं श्रीतुलसीदलैः गृहाण विष्णुभक्तानां सम्प्रदायप्रवर्तकाम् गन्धकपोलकस्तूरी कर्पूरागरुकुङ्कुमैः मिश्रितं चन्दनं तुभ्यं दास्यामि स्वीकुरुः प्रभो कस्तूरीतिलकं चूर्ण हरिद्रातण्डुलैर्युतान् गृहाण गुरुवर्यत्वम् अलङ्कारार्थमक्षतान् मल्लिकामालतीमालां तुलसीदलमालिकाम् एतकादीनि पुष्पाणि गृह्णीष्व गुरुसत्तमां वनस्पतिरसोत्पन्नं सुरभिं सुरभिप्रिय महाभोगिन् इमं धूपं गृहाण प्रीतिमान् भव वर्तिद्वययुतं साज्यं दीपद्वन्द्वं तमोपहं निरन्तरप्रकाशोऽपि गृहाण कृपया मयि मया नीतं यथाशक्ति यथा कालं यथा धनं भक्षोपदं सदद्याज्य क्षीराद्यन्वितमोदनं शुण्ठीरामटजम्बीर लवणादिसमन्वितं तक्रं च चन्दनोशीर कर्पूरघुसृडान्वितं पानीयं च हरौ वायौ निवेद्य त्वं गुरुत्तम भुक्त्वा परिजनैः साकं तुष्टो भव पितुर्मम श्रीत्येत्यादिदशस्तोत्र पठनं ते करोम्यहं साङ्गभोजनसाफल्य सिद्धिः स्वीकुरु सद्गुरो वरदौ भक्तलोकस्य गरदौ सकलापदाम् उदकेन करौ पादौ प्रक्षालय यतीश्वर कुरुष्वाचमनं स्वामिन् मङ्गलार्थं मया कृतं त्वन्मन्त्रस्तव राजेन सहितं स्वीकुरुः प्रभो कुरुष्वाचमनं स्वामिन् विष्णुपादोदकं पिब गृहाण तुलसीपत्रं गुरुराज प्रसीद मे अपरोक्षीकृतश्रीश विधिबन्धविवर्जित कामचारमया नीतं ताम्बूलं प्रतिगृह्यतां नीराजनाष्टकं स्वामिन् मङ्गलार्थं मया कृतं त्वन्मन्त्रस्थव राजेन सहितं स्वीकुरुः प्रभो राघवेन्द्रगुरुं राज सार्वभौमपदस्थितं रामचन्द्रप्रियं वन्दे राम्बीजप्रतिपादितं रामचन्द्रमहाभक्तं पापाटव्यग्निरूपिणं राघवेन्द्रगुरुं वन्दे द्वितीयाक्षरवेदितं घनाघनाभनीलाङ्गं घनरोगनिवारणं घोरतापत्रयहरं तृतीयावेदितं भजे वेदान्तसारसर्वज्ञं वेदव्यासपदार्चकं प्रह्लादस्यांशसम्भूतं तुरीयार्णवगतं भजे द्रावक्यन्तं पिशाचारिन् द्राघिमामयहारकं द्राग्भक्तेष्टप्रदं वन्दे पञ्चमाक्षरवेदितं यथाशक्ति यथा भक्ति
सेवकानां फलप्रदं यवनाद्यैश्च संसेव्यं वन्दे षष्ठप्रपञ्चितं नन्दतीर्थकृतानेक ग्रन्थभावप्रकाशकम् अघविद्रावकं वन्दे सप्तमाक्षरवेदितं मानदं मध्वभक्तानां शठानां मानहानिदं मान्यं विरोधिनां चापि वन्दे वसुनिरूपितम् इति श्रीराघवेन्द्राष्ट अक्षरमन्त्रात्मकस्तवं नीराजनेषु पठतां राघवेन्द्रप्रसीदति सुवर्णरत्नखचितं पुष्पं पुष्पाञ्जलिं तव श्रीराघवेन्द्रगुरुराट् ददामि स्वीकुरुः प्रभो जय शब्दैः पाहि शब्दैः गद्यैः पद्यैः प्रदक्षिणां करोमि राघवेन्द्रार्य सन्तुष्टो भव सर्वदा गुरुराट् राघवेन्द्रस्य एकैकस्मिन् प्रदक्षिणे सप्तद्वीपमहीयात्रा फलं विन्दति मानवः बाहुभ्यामतजानुभ्यां शिरसा मनसा हृदा पञ्चाङ्गकं प्रणामं ते पूर्वेभीष्टार्थदायिने तव सेवारतान् कांश्चित् भक्तान् प्रेषय मां प्रति तेषां मनोरथं तात मया पुत्रेण पूरय अथवा करुणासिन्धो मयि सन्निहितः सदा पुत्रस्य मम वाक्येन सर्वेष्टदो भव येन केनाप्युपायेन दूने दुर्यशसा भुवि माहात्म्यं मयि विन्यस्य कुरु मां लोकपूजितं युक्तायुक्तमजानानो याचे त्वां बालवद्गुरो दातात्राता दयालुस्त्वं यथेच्छसि तथा कुरु सर्वज्ञाय स्वतन्त्राय भक्तक्लेशविनाशिने उदारचेतसे किं ते वदे मद्भारवाहिने ब्राह्मे मुहूर्ते चोत्थाय शयनाविधि यत्कृतं मनोवाक्कायजनितं कर्म यद्वा शुभाशुभं तत्सर्वं प्रीतये भूयात् पादयोस्ते समर्पये क्षणे क्षणे पराधांस्तान् मत्कृतान् वै सहस्रशः क्षमस्व गुरुराजेन्द्र प्रसीदतनये मयि एवं यः कुरुते पूजां सकृत्वापि बहिर्हृदि गुरुराजप्रसादेन भुक्तिं मुक्तिं च विन्दति दिने दिने प्रकुर्वीत गुरुवारे विशेषतः पूजाकालेऽथवा भक्त्या गुरुराजस्य सन्निधौ इदं च पूजापटलं पठतां सकलापदः नश्यन्ति साङ्गपूजायाः फलं प्राप्नोत्यसंशयः इति श्रीमत्कृष्णावधूतपण्डितकृत श्रीमद्राघवेन्द्रतन्त्रे प्रत्यक्षसिद्धिप्रदे गुरुपूजाविधानं नाम चतुर्थपटलः। हरि ओं श्रीकृष्णार्पणमस्तु।